ओम श्री गुरुभ्यो नमः। ओम श्री परमात्मने नमः। अथ श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच ज्ञायसि चेत् कर्मणस्य मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवान् उवाच लोकेऽस्मिन् विदिता निष्ठा पुरा प्रोक्ता मया नघ। ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणाम् अनारम्भान् नैष्कर्म्यां पुरुषोऽश्नुते। च सन्न्यस्य सनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवशं कर्म सर्वप्रकृतिजैर्गुणैः। कर्मेन्द्रियाणि संयम्य यास्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः उच्यते। यस्त्विन्द्रियाणि मनसा नियम्य प्रबध्येऽर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्मज्ञायो ह्यकर्मणः शरीरयात्राभ्यते न प्रसिद्ध्येद कर्मणः। यज्ञात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। तदार्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। सह यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापति अनेन प्रसविद्यद्वमेष ओस्तित्वकामधुक् देवान् भावयथान्नेन ते देव भावयन्तु वः। परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः। तैर्दत्ता न प्रभायेव यो भुङ्क्तेस्तेन एव सः। यज्ञशिष्टासिना सन्तो मुच्यन्ते सर्वकिल्बिषैः। भुञ्जिते चेत् पदं पाप ये पचन्त्यथात्मकारण। अन्नाद् भवन्ति भूतानि पर्जन्याद् अन्नसम्भवः। यज्ञाद् भवति पर्जन्यो यज्ञकर्मसमुद्भवम्। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम्। तस्माद् योगाय तस्माद् सर्वगतं पापं नित्यं सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रं नानुवर्तयति हयः। अगायुरिन्द्रियारामो मोदं पार्थ स जीवते। यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः। आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते। नैव तस्याकृतेनार्थो न कृते नेह कश्चन। न तस्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः। तस्मादसक्तसा सततं कार्यं कर्म समाचर। असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः। कर्मण्यवहि संसिद्धम् आस्थिता जनकार्दयः। लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि। यद्यदाचरति श्रेष्ठता तत्तद्देवेरतो जनः। स यत् प्रमाणं कुरुते लोकस्य धनुवर्धके। न मे पार्थस्ति कर्तव्यं त्रिषु लोकेषु किञ्चन। नानुवाप्तमवाप्तव्यं वर्थ एव च कर्मणि। यदि व्ययं न वर्तेयं जातु कर्मण्यतनिन्द्रितः। ममावाप्तनुवर्धन्ते मनुष्याः
अज्ञानां कर्मसङ्गनं जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचर प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारै विमूढात्मा कर्तहमिति मन्यते तत्तत्वितु महाबाहो गुणकर्मा विभागयो गुणागुणेषु वर्तन्ति इति मत्वा न सज्जते प्रकृते गुणसम्मूढ सज्जते गुणकर्मसु तात्कृत्सन्निधो मन्दान् कृष्णवित् न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्य अध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः एमे मथमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये तु एतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढान्त विद्धिनष्टानचेतसः सदृशं चेष्टते स्वस्याः प्रकृते ज्ञानमानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्यास्ते रागद्वेषौ व्यवस्थितौ तयोर्नवशमागर्ते तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मो भयावहः परधर्मो स्वनुष्ठितः स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अदकेन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वाष्णेय बलादिव नियोजितः कामये श्रीभगवान् उवाच कामयेष क्रोधयेष रजोगुणसमुद्भवः महाशनो महापाप्मा नित्येन मिह वैरिणम् धूमेन व्रियते रश्मिः यथा दर्शो मलेन च यथोर्वेणौरुथं गर्भः तथा तेनेधवामृतम् आरुथं ज्ञानमेधेन ज्ञानिनो नित्यवैरिणं कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिरस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम् तस्माद्योगाय तस्मादिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्नानं प्रजहित्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि परन्यहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धे परसस्तु सः एवं बुद्धे परं बुद्ध्वा संसभ्यात्मना आत्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम्